सन्ददर्श। अग्रिमः श्लोकः। त्वां प्रगृह्य बत भीतभावना भासुरानन सरोजमाशु सा रोषरूषितमुखी सखी पुरो बन्धनाय रशनामुपाददे। त्वां प्रगृह्य बत भीतभावना भासुरानन सरोजम् आशु सा रोषरूषितमुखी सखी पुरः बन्धनाय रशनाम् उपाददे। समीपम् आगतवती अस्ति। कृष्णः किं कुर्वन् अस्ति? दौष्ट्यम् इति चेत् नवनीतं नीत्वा बिडालाय यच्छन् अस्ति। तद्दृष्ट्वा एतस्याः इतोपि अधिकः कोपः जातः। तादृशं कृष्णं एषा आगत्य गृहीतवती। त्वां प्रगृह्य। तदा भवान् कीदृशः जातः आसीत् इति चेत् भीतभावना भासुरानन सरोजः आसीत्। भीतभावना, माता ताडयितुम् आगतवती, सा कुपिता अपि अस्ति इति कारणतः भवतः मनसि निश्चयेन भीतिः जाता एव अस्ति। अतः भीतस्य भावना भवतः मुखे आसीत्। अतः भीतभावना अस्ति, तेन भवतः आननम् इतोपि भासुरं। भासुरं नाम प्रकाशमानम् इति। मुखे भीतभावना प्रकाशते, अतः भीतभावना भासुराननम् आसीत्। आननं मुखम्, आननमेव सरोजं मुखकमलम्। आननसरोजं कथमस्ति इति चेत् भीतभावना भासुरम् अस्ति। भीतस्य भावनया प्रकाशितम् अस्ति। तादृशं भवन्तम् आशु प्रगृह्य। आशु झटिति एव सा गृहीत्वा गृहीत्वा रोषरूषितमुखी, तस्याः यशोदायाः मुखं रोषेण रूषितम् अभवत्। अत्यन्तं कोपेन तस्याः मुखं किञ्चित् रूषितं, विकारं गतमासीत्। तादृशी भूत्वा रोषरूषितमुखी भूत्वा सखी पुरतः, तावता एव प्रायशः यशोदायाः काश्चन सख्यः अपि तत्र आगता। सखीनां पुरतः एव कृष्णः एतादृशं दौष्ट्यम् आचरितवान् इति तस्याः कोपः इतोपि अधिकः आगतः। अतः सा सखीपुरः, सर्वासां सखीनां पुरतः एव तव बन्धनाय निश्चयं कृतवती। एषः बालः बन्धव्यः इति निर्णयं कृतवती। अतः बन्धनाय सा रशनाम् उपादते। बन्धनाय रज्जु अपेक्षिता। सा इतस्ततः दृष्टवती, कटिमध्ये रज्जुः या भवति सा रशना शब्देन कथ्यते। मेखला रशना, अत्र तु रज्जुशब्दः केवलम् उक्तः अस्ति व्याख्याने, अत्र तु रशना शब्दस्य सा रज्जुं स्वीकृतवती। अतः तस्य बन्धनाय, भवतः बन्धनाय रशनाम् उपादते, स्वीकृतवती, रज्जुं स्वीकृतवती। यदि एतस्य बन्धनं न क्रियते, पुनः अन्यत्र कुत्रचित् गत्वा अन्यत् किमपि दौष्ट्यम् एषः कुर्यात् इति चिन्तयित्वा सा भवतः बन्धनं करणीयमिति निश्चित्य बन्धनाय बन्धनरज्जुं रशनां सा उपादते, स्वीकृतवती। तर्हि यशोदा समीपम् आगतवती। तदा तव मुखं भीतभावना भासुरानन सरोजम्, तादृशः आसीत् भवान्। भीतभावना मुखे आसीत्, तस्मात् कारणात् मुखम् इतोपि भासुरम् आसीत्। तादृशमुखकमलसहितं भवन्तम् आशु प्रगृह्य, झटिति, आशु झटिति अव्ययं, प्रगृह्य गृहीत्वा सा, अत्र बत इत्येकमस्ति,
बत इत्यस्य विशेष अर्थः कोऽपि नास्ति। अहो इत्यर्थे प्रयोगः क्रियते अस्य अव्ययस्य। अहो बत महत्पापं कर्तुं व्यवसिता वयं। हन्त इत्यर्थेव बत शब्दस्यापि प्रयोगः। अतः बत सा यशोदा रोषरूषितमुखी सती, कोपेन मुखविकारं कृतवती सती, रोषरूषितमुखी सती सखीनां पुरतः एव तव बन्धनाय, तव बन्धनं कर्तुं रशनाम् उपाददे, रज्जुं सा गृहीतवती। प्रायशः कटौ धृतां रज्जुमेव स्वीकृतवती अपि स्यात्, सा रशनाम् उपाददे गृहीतवती इति अस्य श्लोकस्य तात्पर्यम्। अग्रिमः श्लोकः। बन्धुमिच्छति यमेव सज्जनः तं भवन्तमयि बन्धुमिच्छति, सा नियुज्य रशना गुणान् बहून् द्व्यङ्गुलो नमखिलं किलैक्षत। बन्धुम् इच्छति यम् एव सज्जनः तं भवन्तम् अयि बन्धुम् इच्छति, सा नियुज्य रशना गुणान् बहून् द्व्यङ्गुलोनम् अखिलं किल ऐक्षत। बहु सुन्दरमस्ति एतद् पद्यम्। यशोदा भगवन्तं कृष्णं बन्धुम् इच्छति, बन्धनं कर्तुम् इच्छति। बध्नाति इति क्रियापदमस्ति, तस्य तुमुन् प्रत्ययान्ते रूपं भवति बन्धुम्, बद्धुं न बन्धुम् इति तुमुन्नन्तं रूपं भवति। सा यशोदा इदानीं कृष्णं बन्धुम् इच्छति। कीदृशः कृष्णः इति चेत् यं जनं सर्वोऽपि सज्जनः बन्धुम् इच्छति। सर्वः अपि सज्जनः यः अस्ति सः सर्वोऽपि सज्जनः मम बन्धुः कः भवतु इति इच्छति इति चेत् कृष्णः मम बन्धुः भवतु इति इच्छति। कृष्णं बन्धुम् इच्छति नाम कृष्णः मम बन्धुः नाम बान्धवः भवतु इति सर्वेपि जनाः इच्छति। अतः सज्जनः यं बन्धुम् इच्छति, तत्र बन्धुशब्दस्य द्विधा प्रयोगः अस्ति। प्रथमः यः बन्धुशब्दः अस्ति उकारान्तपुल्लिङ्गः बन्धुशब्दः, तस्य द्वितीयाविभक्ति एकवचनं बन्धुम्। जनः भगवन्तं कृष्णं बन्धुम् इच्छति, बान्धवत्वेन इच्छति। यं जनं सज्जनः बन्धुम् इच्छति, बन्धुत्वेन इच्छति, तादृशं भवन्तं यशोदा बन्धुम् इच्छति, बन्धनं कर्तुम् इच्छति। अयि अहो सा यशोदा बहून् रशनागुणान् नियुज्य, पूर्वम् एकां रशनां स्वीकृतवती। रशनायां गुणाः भवन्ति, गुणशब्दस्य तु रज्जुः इत्येव अर्थः। रशनागुणं स्वीकृतवती, किन्तु एकया रज्ज्वा बन्धनं कर्तुं न शक्यते। प्रायशः लघु आसीत् इति मत्वा सा किं कृतवती इति चेत् एकस्याः अनन्तरम् अन्यां रज्जुं स्वीकृत्य परस्परं रज्जूनां बन्धनं कृतवती। द्वयमभवत्, त्रयमभवत्, चतुर्थमभवत्, एवं रज्जूनां बन्धनं कृतवती। तदनन्तरं कृष्णस्य उदरं परितः तस्य बन्धनं कर्तुं यदा सा प्रयत्नं करोति, यावत् करोति चेदपि द्व्यङ्गुलं ऊनं भवति। रज्जुः एव अङ्गुलद्वयेन न्यूना भवति रज्जुः। इत्युक्ते भगवान् कृष्णः सामान्यः नास्ति, तस्य शरीरस्य बन्धनं करणीयं चेत् कीदृशी रज्जुः अपेक्षिता। कयाचिदपि रज्ज्वा भगवतः बन्धनं कर्तुं न शक्यते एव। इदानीम् अत्यतिष्ठद्दशाङ्गुलम् इति तत्र वर्णनमस्ति किल, ब्रह्मतत्त्वम् अथवा भगवान् यदस्ति, यत्किमपि अस्ति सर्वस्मादपि दशाङ्गुलं सः महतेव भवति।
महानेव भवति इति। तद्वदेव यावत्यः रज्जवः स्वीकृताः चेदपि रज्जूनां परस्परं बन्धनं कृत्वा अनन्तरं प्रयत्नः कृतः चेदपि अङ्गुलद्वयं न्यूनमेव भवति भवतः शरीरम्। कविः वदन्नस्ति रशनागुणान् बहून् नियुज्य अपि द्व्यङ्गुलोनम् अखिलं किल उदैक्षत। द्व्यङ्गुलोनमेव अस्ति किल, अङ्गुलद्वयेन न्यूनमेव अस्ति किल, अखिलं सर्वमपि एतत् अङ्गुलद्वयेन न्यूनमेव अस्ति किल इति सा आश्चर्येण ऐक्षत दृष्टवती। तर्हि बन्धुशब्दः इत्यत्र तु श्लेषः अस्ति। यः सज्जनः भवन्तं बन्धुम् इच्छति तमेव त्वां भवन्तं बन्धुं बन्धनं कर्तुम् इच्छति यशोदा। सा बहून् रशनागुणान् नियुज्य, रज्जूः अनेकाः रज्जूः योजयित्वा बहून् रशनागुणान् नियुज्यापि द्व्यङ्गुलोनम् अखिलम्, अखिलमपि द्व्यङ्गुलेन ऊनम् अभवत्, अङ्गुलद्वयेन न्यूनम् अभवत् इति ऐक्षत किल, दृष्टवती खलु इति अन्यः। अग्रिमः श्लोकः। विस्मितोत्स्मितसखी जनेक्षिताम् खिन्नसन्नवपुषं निरीक्ष्यताम् नित्यमुक्तवपुरप्यहो हरे बन्धमेव कृपयान्वमन्यथाः। विस्मितोत्स्मितसखी जनेक्षिताम् स्विन्नसन्नवपुषं निरीक्ष्य ताम् नित्यमुक्तवपुः अपि अहो हरे बन्धम् एव कृपया अन्वमन्यथाः। विस्मितोत्स्मितसखी जनेक्षिता। यशोदायाः सख्यः अपि इदानीं द्रष्टुम् आगताः सन्ति। सखी पुरः इति पूर्वतनश्लोके उक्तमस्ति, सखीनां पुरतः इति। आगताः सख्यः विस्मितेन उत्स्मिताः अभवन्। अत्यन्तम् आश्चर्यम् अभवत् इति कारणतः विस्मिताः अपि अभवन्, उत्स्मिताः। तासां मुखतः स्मितं लघुहासः मन्दहासोऽपि बहिरागतः। तथा अभवन्। विस्मिताः उत्स्मिताः सखीजनाः एतां दृष्टवन्तः, ईक्षितवत्यः। एवं या दृष्टा सा यशोदा विस्मितोस्मितसखी जनेक्षिता सा स्विन्नसन्नवपुः अपि अभवत्। कृष्णस्य बन्धनप्रयत्ने तस्याः शरीरं सर्वं स्विन्नम् अभवत्, स्वेदसहितम् अभवत्। स्विद्यति तस्यैव स्विन्नम्, स्विन्नमपि अभवत्। तथैव सा सन्ना अपि अभवत्। सन्ना शदृ विशरणगत्यवसाधनेषु इति धातुः, तस्य अवसादनं जातं, श्रान्ता इति तात्पर्यं। स्विन्नापि अभवत्, सन्नापि अभवत्। अतः स्विन्नसन्नवपुः अभवत्। तस्याः शरीरं वेदसहितमपि अभवत्, श्रान्तमपि अभवत्। अतः स्विन्नसन्नवपुषं तां निरीक्ष्य यशोदायाः स्थितिः एतादृशी अभवत् इति कृष्णः निरीक्षितवान्। निरीक्ष्य सः अनन्तरं नित्यमुक्तवपुरपि, कृष्णस्य वपुः शरीरमिदस्ति तद् सर्वदा मुक्तमेव, नित्यमुक्तमेव। कोऽपि भगवतः बन्धनं कर्तुं न शक्नोति। भगवतः शरीरं तु नित्यमुक्तमस्ति। नित्यमुक्तवपुः अपि भवान् हरे बन्धमेव अन्वमन्यथाः। किमर्थमिति चेत् कृपया यशोदायाः विषये भवतः मनसि कृपा उत्पन्ना अभवत्। अतः कृपया भवान् स्वस्य शरीरस्य बन्धनमपि अन्वमन्यथाः अङ्गीकृतवान्। इत्युक्ते
सा प्रयत्नं करोति चेत् यावन्तं प्रयत्नं करोति चेदपि बन्धुं न शक्नोति। जगतीतले विद्यमानाः सर्वाः रज्जूः आनयति चेदपि द्व्यङ्गुलम् अधिकमेव तिष्ठति, बन्धुं न शक्नोति। अतः एवमेव भवति चेत् माता श्रान्तापि अस्ति, खिन्नापि अस्ति इति मत्वा कृपया भवानेव बन्धनम् अङ्गीकृतवान्। इत्युक्ते प्रायः शरीरं तथोपि यथा न वर्धेत तथा सः बन्धनम् अङ्गीकृतवान् इति अस्य श्लोकस्य अर्थः। अतः विस्मितोस्मित सखीजनेक्षिताम्, विस्मिताः उत्स्मिताश्च याः सख्यः सन्ति, सखीजनः यः अस्ति, तादृशसखीजनेन ईक्षितां दृष्टां स्विन्नसन्नवपुषम्, यत् वपुः स्विन्नमपि अस्ति सन्नमपि अस्ति, स्वेदसहितमपि अस्ति श्रान्तमपि अस्ति, तादृशशरीरवतीं तां यशोदां निरीक्ष्य दृष्ट्वा हे हरे कृष्ण भवान् नित्यमुक्तः अपि, यः स्वयं सर्वदापि मुक्तः अस्ति तादृश नित्यमुक्तवपुः अपि तादृशोऽपि कृपया बन्धनं बन्धमेव अन्वमन्यथाः अङ्गीकृतवान्। अग्रिमं श्लोकद्वयमस्ति, कुर्मः। स्थीयतां चिरमुलूखले खला इत्यागता भवनमेव सा यदा प्रागुलूखलभिलान्तरे तदा सर्पिरर्पितमदन्नवस्थितः। स्थीयतां चिरम् उलूखले खला इति आगता भवनम् एव सा यदा प्राक् उलूखलबिलान्तरे तदा सर्पिः अर्पितम् अदन् अवस्थितः। एवं यथा कथञ्चित् महता प्रयत्नेन कृष्णस्य उदरे रज्जुं बद्ध्वा सा उलूखले बन्धनं कृतवती। अनन्तरं सा एकं वाक्यमपि उक्तवती, यशोदा खला चिरम् उलूखले स्थीयताम्, हे खला दुष्टा त्वया चिरं दीर्घकालपर्यन्तम् उलूखले एव स्थीयताम्, त्वम् अस्मिन् उलूखले एव दीर्घकालं तिष्ठ इति। स्थीयतां चिरम् उलूखले खला, हे खला चिरम् उलूखले स्थीयताम् इति उक्त्वा यशोदा भवनम् आगतवती। पार्श्वे विद्यमानं गृहं सा तत्र गतवती। भवनमेव सा यदा गतवती तदा भवान् किं कृतवान् इति चेत् प्राक् उलूखलबिलान्तरे अर्पितं सर्पिः अदन् अवस्थितः। पूर्वमेव मातुः आगमनात् पूर्वमेव किं कृतवान् आसीत् इति चेत् नवनीतम् उलूखलस्य बिले अर्पितवान् आसीत्। उलूखलस्य रन्ध्रं बिलं यदस्ति तत्र एव सः नवनीतं पूर्वं सर्पिः नाम घृतमपि सः तत्र अर्पितवान् आसीत्। अतः तादृशं सर्पिः अपि प्रायशः अत्र सर्पिशब्दस्य नवनीतम् इत्यपि अर्थः स्यात्। अतः तद् सर्पिः यद् अर्पितवान् आसीत् तद् अदन् स्थितः, तदेव खादन् सः स्थितवान्। किञ्चित् नवनीतम् ओतवे दत्तवान् अस्ति, पुनः किञ्चित् सर्पिः। नवनीतम् इत्यपि अर्थः अस्ति वा इति मया द्रष्टव्यं, झटिति न स्मरामि। घृतम् इति तु अर्थः अस्ति। पूर्वम् अर्पितं सर्पिः तत् खादन् सः अदन् खादन् सः अवस्थितः, तत्रैव स्थितः अभवत्। कियत् सुन्दरं वर्णनमस्ति पश्यन्तु। बालः यत्किञ्चित् खाद्यं लभ्यते चेत् अनन्तरं खादामः इति कुत्रचित् संरक्षति। तद्वदेव कृष्णः किं कृतवान् आसीत् इति चेत् सर्पिः उलूखलस्य बिले अर्पितवान् आसीत्। अतः प्राक् पूर्वमेव उलूखलबिलान्तरे उलूकस्य बिलमध्ये अर्पितं संस्थापितं सर्पिः यदस्ति तदेव सः अदन् खादन् सः अवस्थितः
स्थितः अभूत्। माता तर्जयित्वा गतवती, एषः एतद् खादन् तत्रैव स्थितवान्। अन्तिमः श्लोकः। यद्यपाशसुगमो विभो भवान् संयतः किमु सपाशयानया एवमादि दिविजैरभिष्टुतो वातनाथ परिपाहि मां गदात्। यदि अपाशसुगमः विभो भवान् संयतः किमु सपाशया अनया एवं आदि दिविजैः अभिष्टुतः वातनाथ परिपाहि मां गदात्। यदि अपाशसुभगः विभो इति संबोधनं, हे विभो भगवन् विष्णो भवान् अपाशसुभगः, पाशबद्धः न भवति चेदेव सुभगः सुन्दरः। यदि अपाशसुभगः भवान् संयतः इति चेत् किमु सपाशया अनया, पाशसहितया अनया स्थित्या इति स्यात्। सपाशसहितया अनया संयतः बद्धः यदस्ति, एतत् किमेतत्? यदि अपाशसुभगः विभो भवान् अनया संयतः इति किमु? एकक्षणम्, अस्य अर्थः मया न दृष्टः अस्ति। एकक्षणम्, समीचीनं। ये अपाशाः सन्ति तेषां निमित्तं भवान् सुभगः। अपाशः नाम बन्धरहिताः, बन्धरहिताः नाम संसारबन्धरहिताः ये सन्ति तेषां सर्वेषां भवान् सुगमः। येषां सांसारिकबन्धनानि न सन्ति ते कृष्णं सुखेन प्राप्तुं शक्नुवन्ति। अतः अपाशानां सुगमः भवान् अस्ति। भवान् इदानीं सपाशया अनया संयतः। एषा यशोदा अस्ति, सा पाशसहिता अस्ति, इत्युक्ते संसारपाशोऽपि तस्याः अस्ति, तथा इदानीं पाशं गृहीतवती अस्ति। तादृश्या यशोदया भवान् संयतः। एतद् आश्चर्यस्य विषयः। येषां सांसारिकबन्धनादिकं नास्ति तादृशाः भवन्तं सुखेन गन्तुं शक्नुवन्ति। तादृशः भवान् इदानीं सपाशया पाशसहितया यशोदया बद्धः अस्ति इति विशेषः। संयतः किमु? संयतः बद्धः किमु? एवमादि दिविजैः अभिष्टुतः। कृष्णं दृष्ट्वा दिविजाः सर्वेपि अभिष्टुतः स्तुतः भवति। एवमादि इत्येवं प्रकारेण दिविजैः सर्वैरपि अभिष्टुतः स्तूयमानः अभवत्, स्तुतः अभवत्। तादृशः भवान् अन्ते कविः यथा पूर्वं वदति, परिपाहि मां गदात्। हे श्रीमन्नारायण, मां गदात्, अनारोग्यात् अस्वास्थ्यात् परिपाहि इति यथा पूर्वम् अस्मिन्नपि अन्तिमे श्लोके, दशकस्य अन्तिमे श्लोके गदात् मां परिरक्षतु इति प्रार्थनां कृतवान् अस्ति। एवम् उलूखलबन्धनम् इति दशकम् अद्य समाप्तम्।